अथ श्रीमोतम्पल्ली भीमसेनदशकम्। मोतम्पल्लीकृतावासमोतम्पल्लीलयाक्षकम्। जघानयो जीवघनम् भीमसेनम् भजे निशम्। भीमसेनम् भीमसेनापतिम् भीतिभयप्रदम्। भूभारहारिणम् भाग्यश्रीशभक्तम् भजे निशम्। धीमदानन्दतीर्थार्यम् धीमदान्धमतान्तकम्। भूरिभाग्यभरम् भूपम् भीमसेनम् भजे निशम्। हरीक्षणक्षणम् क्षोणीक्षेमकारम् प्रतिक्षणम्। शर्वशक्रप्रणेतारम् भीमसेनम् भजे निशम्। शतजन्महरिध्यानपटुम् प्राणविनायकम्। दुर्ज्ञानपाटनपटुम् भीमसेनम् भजे निशम्। 32 महत्तत्त्वसुविग्रहम्। प्रलयेऽप्यूर्जितज्ञानम् भीमसेनम् भजे निशम्। 21 भास्वरस्वरम्। भाविभूसुरनेतारम् भीमसेनम् भजे निशम्। अवतारत्रयोच्छ्रायमवनीतारणोन्मुखम्। अवनीसुरसंसेव्यम् भीमसेनम् भजे निशम्। उत्तरादिमठाधीशशिष्यैः पूजारवंशजैः आराधितम् सुराराध्यम् भीमसेनम् भजे निशम्। वायुमायुष्यदातारम् मायाशतनिकृन्तनम्। कायवाङ्नायकम् वन्दे छायानन्दनवन्दितम्। सत्यात्मतीर्थशिष्येण वादिराजेन निर्मितम्। मोतम्पल्ली भीमसेनदशकम् पठताम् शुभम्। इति श्रीमोतम्पल्ली भीमसेनदशकम्। भारतीरमणमुख्यप्राणान्तर्गत। श्रीकृष्णार्पणमस्तु।